उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिका स्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् नाकवचम् नार्गला स्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम् कुञ्जिका पाठमात्रेण दुर्गा पाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनेव पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिद्धे कुञ्जिका स्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ लौं हूं क्लीं जों सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मरुमर्दिनी नमः कैटवहारिण्यै नमस्ते महिषादिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी जागतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी धाम् ह्रीं ॐ दुर्जटेः पत्नी वाम् वीम् ॐ वागधीश्वरी क्रां ह्रीं ह्रों कालिका देवी शां श्रीं शुं मे शुभम् कुरु हुं हुं हुङ्काररूपिण्यै जं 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 भनादिनी धां ह्रीं ह्रों भैरवी भद्रे भवान्यै ते नमो नमः अङ्कम् जं टं तं पं यं शं भीं धूम् ऐं वीं हं शं भियाग्रम् भियाग्रम् त्रोटय त्रोटय दीप्तम् कुरु कुरु स्वाहा पां भीं ॐ पार्वती पूर्णा सां क्लीं हुं खेचरी तथा सां श्रीं सों सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिका स्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवि हीना सप्तशतीम् पठे नातस्य जायते सिद्धि शरण्ये रोदनम् यथा।